श्री शनि अष्टोत्तरशतनाम अष्टोत्तरशतनामस्तोत्रम् शनिश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमोन्नमः सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमः घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः मन्दाय मन्दचेष्टाय महनीयगुणात्मने पादाय महेशाय नमो नमः छायापुत्राय शर्वाय शरतोणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः वेद्याय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः वैराग्यदाय वीराय वीतरोगभयाय च परेशाय विश्ववन्द्याय ते नमः वृद्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणाय पदुदत्त्रे च नमो नमः विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः ज्येष्ठा पत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौ गणाशकर्याय पुष्टिदाय नमो नमः स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः धनुर्मण्डलसंस्थाय धनधाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनाम्पतये नमः खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्यागणस्तुत्याय ते नमः नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः धीराय दिव्यदेहाय धीनार्ति रणाय च दैन्यनाशकराय आर्याजनगण्याय ते नमः क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कळत्रपुत्रशत्रुत्वकारणाय नमो नमः परिपोषितभक्ताय परभीतिहराय च भक्तसङ्गमनोभीष्टफलदाय नमो नमः इत्थं शनेश्चराय इदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मत्यो दीर्घमायुर्वाप्नुयात् इति श्रीशनि अष्टोत्तरशतनामस्तोत्रम्